Chapter 16, Sloka 16. अनेकचित्तविभ्रान्ताः, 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 मोहजालसमावृताः, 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 अनेकचित्तविभ्रान्ताः, मोहजालसमावृताः, अनेकचित्तविभ्रान्ताः, मोहजालसमावृताः, अनेकचित्तविभ्रान्ताः, मोहजालसमावृताः, अनेकचित्तविभ्रान्ताः, मोहजालसमावृताः, अनेकचित्तविभ्रान्ताः, मोहजालसमावृताः, प्रसक्ता कामभोगेषु, प्रसक्ता कामभोगेषु, प्रसक्ता कामभोगेषु, पतन्ति नरकेषु च, पतन्ति नरकेषु च, पतन्ति नरकेषु च, प्रसक्ता कामभोगेषु, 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 पतन्ति नरकेषु च, अनेकचित्तविभ्रान्ताः, मोहजालसमावृताः, प्रसक्ता कामभोगेषु, पतन्ति नरकेषु च। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.